त्रयंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव वंदनान् मृत्योर्मुच्यमामृतात् ओम नमः शंभवाय च मयोभवाय च ओम नमः शंकराय च मयस्कराय च ओम नमः शिवाय च शिवतराय च शिवगीता प्रथमोऽध्यायः सूत उवाच अतः तत्संप्रवक्ष्यामि शुद्धं कैवल्यमुक्तिदं अनुग्रहान् महेशस्य भवदुःखस्य भेषजम् न कर्मणामनुष्ठानैर्न दानैस्तपसापि वा कैवल्यं लभते मर्त्यः किन्तु ज्ञानेन केवलम् रामाय दण्डकारण्ये पार्वतीपतिना पुरा या प्रोक्ता शिवगीताख्या गुह्याद्गुह्यतमा हि सा यस्या श्रवणमात्रेण नृणां मुक्तिर्ध्रुवं भवेत् पुरा सनत्कुमाराय स्कन्देनाभिहिता हि सा सनत्कुमारः प्रोवाच व्यासाय मुनिसत्तमाः मह्यं कृपातिरेकेन प्रददौ बादरायणः उक्तं च तेन कस्मैचित् न दातव्यम् इदं त्वया सूतपुत्रान् यथा देवाः क्षुभ्यन्ति च शपन्ति च अत पृष्टो मया विप्रा भगवान् बादरायणः भगवन् देवता सर्वाः किं क्षुभ्यन्ति शपन्ति च तासाम् अत्रास्ति का हानिः यया कुप्यन्ति देवताः पाराशर्यो अत माम् आह यत्पृष्टं शृणु वत्स तत् नित्याग्निहोत्रिणो विप्राः सन्ति ये गृहमेधिनः त एव सर्वफलदाः सुराणां कामधेनवः भक्ष्यं भोज्यं च पेयं च यद्यद् इष्टं सुपर्वणाम् अग्नौ हुतेन हविषा तत्सर्वं लभ्यते दिवि नान्यद् अस्ति सुरेशानाम् इष्टसिद्धिप्रदं दिवि दोग्री धेनुर्यथा नीता दुःखदा गृहमेधिनां तथैव ज्ञानवान् विप्रो देवानां दुःखदो भवेत् त्रिदशास्तेन विघ्नन्ति प्रविष्टा विषयं नृणां ततो न जायते भक्तिः शिवे कस्यापि देहिनः तस्मात् अविदुषां नैव जायते शूलपाणिनः यथा कथञ्चिज्जातापि मध्ये विच्छिद्यते नृणां जातं वापि शिवज्ञानं न विश्वासं भजत्यलम् विषयऊचुः यद्येवं देवता विघ्नम् आचरन्ति तनूभृतां पौरुषं तत्र कस्यास्ति येन मुक्तिर्भविष्यति सत्यं सूतात्मज ब्रूहि तत्र उपायो अस्ति वा न वा सूत उवाच कोटिजन्मार्जितैः पुण्यैः शिवे भक्तिः प्रजायते इष्टापूर्तादिकर्माणि तेन आचरति मानवः शिवार्पणदिया कामान् परित्यज्य यथाविधि अनुग्रहात् तेन शम्भोः जायते सुदृढो नरः
ततो बीता पलायन्ते विघ्नं हित्वा सुरेश्वराः जायते तेन शुश्रूषा चरिते चन्द्रमौलिनः शृण्वतो जायते ज्ञानं ज्ञानादेव विमुच्यते बहुना अत्र किमुक्तेन यस्य भक्तिः शिवे दृढा महापाप उपपापौग कोटिग्रस्तोऽपि मुच्यते अनादरेण शाट्येन परिहासेन मायया शिवभक्तिरतश्चेत् स्यात् अन्त्यजोऽपि विमुच्यते एवं भक्तिश्च सर्वेषां सर्वदा सर्वतो मुखी तस्यां तु विद्यमानायां यस्तु मर्त्यो तमुच्यते संसारबन्धनात् तस्मात् अन्यः को वास्ति मूढधी नेमाद्यस्तु कुर्वीत भक्तिं वा द्रोहमेव वा तस्यापि चेत् प्रसन्नोऽसौ फलं यच्छति वाञ्छितम् वृद्धं किञ्चित् समादाय क्षुल्लकं जलमेव वा यो दत्ते नियमेनासौ तस्मै दत्ते जगत्त्रयम् तत्रापि अशक्तो नेमात् नमस्कारं प्रदक्षिणा यः करोति महेशस्य तस्मै तुष्टो भवेत् शिवः प्रदक्षिणासु अशक्तोऽपि यः स्वान्ते चिन्तयेत् शिवम् गच्छन् समुपविष्टो वा तस्य अभीष्टं प्रयच्छति चन्दनं बिल्वकाष्ठस्य पुष्पाणि वनजान्यपि फलानि तादृशान्येव यस्य प्रीतिकराणि वै दुष्करं तस्य सेवायां किमस्ति भुवनत्रये वन्येषु यादृशी प्रीतिः वर्तते परमईशितुः उत्तमेष्वपि नास्त्येव तादृशी ग्रामजेष्वपि तं त्यक्त्वा तादृशं देवं यः सेवेत अन्यदेवताम् स हि भागीरथीं त्यक्त्वा काङ्क्षते मृगतृष्णिकाम् किन्तु यस्यास्ति दुरितं कोटिजन्मसु सञ्चितं तस्य प्रकाशते नायम् अर्थो मोहान्धचेतसः न कालनियमो यत्र न देशस्य स्थलस्य च यत्रास्य चित्तं रमते तस्य ज्ञानेन केवलम् आत्मत्वेन शिवस्यासौ शिवशायुज्यम् आप्नुयात् अतिस्वल्पतरायुः श्रीर्भूतेषां चाधिपोऽपि यः स तु राजा अहमस्मीति वादिनम् अन्ति सान्वयम् कर्तापि सर्वलोकानाम् अक्षय ऐश्वर्यवानपि शिवः शिवो अहमस्मीति वादिनं यं च कञ्चन आत्मना सह तादात्म्य भागिनं कुरुते भृशं धर्मार्थकाममोक्षाणां पारं यस्य अतयेन वै मुनियस्तत्प्रवक्ष्यामि व्रतं पाशुपताभिधं कृत्वा तु विरजां दीक्षां ऊतिरुद्राक्षधारिणः जपन्तो वेदसाराख्यं शिवनामसहस्रकं सन्त्यज्य तेन मर्त्यत्वं शैवीं तनुमवाप्स्यत ततः प्रसन्नो भगवान् शङ्करो लोकशङ्करः भवतां दृश्यतां येत्य कैवल्यं वहा प्रदास्यति रामाय दण्डकारण्ये यत्प्रादात् कुम्भसम्भवः तत्सर्वं वहा प्रवक्ष्यामि शृणुध्वं भक्तियोगिनः इति श्रीपद्मपुराणे उपरिभागे शिवगीतासु उपनिषत्सु ब्रह्मविद्यायां
Yogashastre Shivaraghava Samvade Shiva Bhakti Utkarshana Nirupanam Nama Pratamodhyayaha.